ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृतिवन्तोऽष्टुयमानोऽप्यगुणोऽपि भृगुजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र निगन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र द्वात्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वात्रिंशे पाठे तत्र भाषार्थकेषु धातुषु लजि अजि दसि भृशि ऋषि शीक रुसि नटपुटि एते धातवः पठिताः। तदनन्तरं तत्र जि इति धातुः भाषार्थकः पठितुमारब्धः पठ्यमानः वर्तते। अस्य गते पाठे लट एव रूपाणि उक्तानि। गते पाठे व्याख्याभागः स्पृष्टः नाभूत् इति एतावानेव विशेषः गते द्वात्रिंशे पाठे प्रवृत्तः। अधुना तावत् चुरादिप्रकरणस्य अस्य अस्मत्क्रमे तत्र त्रयस्त्रिंशः पाठः आरब्धः भवति। त्रयस्त्रिंशेऽस्मिन् पाठे जी धातोः लिट आरभ्य रूपाणि वयं वदामः आदौ, तदनन्तरम् अग्रिमान् धातूनपि पश्यामः। जाययाञ्चकार जाययाञ्चक्रतुः जाययाञ्चक्रुः जाययाञ्चकर्थ जाययाञ्चक्रतुः जाययाञ्चक्र जाययाञ्चकार जाययाञ्चकर जाययाञ्चक्रुव जाययाञ्चक्रुम भुविलिटि जाययां बभूव जाययां बभूवतुः जाययां बभूवुः जाययां बभूविध जाययां बभूवथुः जाययां बभूव जाययां बभूव जाययां बभूविव जाययां बभूविम असिलिटि जाययामास जाययामासतुः जाययामासुः जाययामासिथ जाययामासथुः जाययामास जाययामास जाययामासिव जाययामासिम। ततः इति परस्मैपदपक्षे रूपाणि उक्तानि। आत्मनेपदपक्षे जाययाञ्चक्रे जाययाञ्चक्राते जाययाञ्चक्रिरे जाययाञ्चकृषे जाययाञ्चक्राथे जाययाञ्चकृध्वे जाययाञ्चक्रे जाययाञ्चकृवहे जाययाञ्चकृमहे। लुटि परस्मैपदपक्षे जाययिता जाययितारौ जाययितारः जाययितासि जाययितास्थः जाययितास्थ जाययितास्मि जाययितास्वः जाययितास्मः। आत्मनेपदपक्षे जाययिता जाययितारौ जाययितारः जाययितासे जाययितासाथे जाययिताद्वे जाययिताहे जाययितास्वहे जाययितास्महे। लृटि परस्मैपदपक्षे जाययिष्यति जाययिष्यतः जाययिष्यन्ति जाययिष्यसि जाययिष्यथः जाययिष्यथ जाययिष्यामि जाययिष्यावः जाययिष्यामः। आत्मनेपदपक्षे जाययिष्यते जाययिष्येते जाययिष्यन्ते जाययिष्यसे जाययिष्येथे जाययिष्यध्वे जाययिष्ये जाययिष्यावहे जाययिष्यामहे। लोटि परस्मैपदपक्षे जाययतु जाययतां जाययतु जाययतात् जाययतां जाययन्तां जाययतु जाययतां जाययन्तु। पुनः वदामि जाययतु जाययतात् जाययतां जाययन्तु जायय जाययतात् जाययतं जाययत जाययानि जाययाव जाययाम। आत्मनेपदपक्षे जाययतां जाययेतां जाययन्तां जाययस्व जाययेथां जाययध्वं जाययै जाययावहै जाययामहै। लङि परस्मैपदपक्षे
अजाययत अजाययताम् अजाययन् अजाययः अजाययतम् अजाययत अजाययम् अजाययाव अजाययाम आत्मनेपदपक्षे अजाययत अजाययेताम् अजाययन्त अजाययथाः अजाययेथाम् अजाययध्वम् अजायये अजाययावहि अजाययामहि विधिलिङ्गि परस्मैपदपक्षे जाययेत जाययेतां जाययेयुः जाययेः जाययेतं जाययेत जाययेयं जाययेव जाययेम आत्मनेपदपक्षे जाययेत जाययेयातां जाययेरन् जाययेथाः जाययेयाथां जाययेध्वं जाययेय जाययेवहि जाययेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे जाय्यात् जाय्यास्तां जाय्यासुः जाय्याः जाय्यास्तं जाय्यास्ता जाय्यासं जाय्यास्व जाय्यास्म आत्मनेपदपक्षे जाययीषीष्ट जाययीषीयास्तां जाययीषीरन् जाययीषीष्ठाः जाययीषीयास्थां जाययीषीध्वं जाययीषीय जाययीषीवहि जाययीषीमहि। ततः लुङि परस्मैपदपक्षे अजीजयत् अजीजयेत् अजीजयत् अजीजयताम् अजीजयन् अजीजयः अजीजयतम् अजीजयत अजीजयम् अजीजयाव अजीजयाम आत्मनेपदपक्षे अजीजयत अजीजयेताम् अजीजयन्त अजीजयथाः अजीजयेथाम् अजीजयध्वम् अजीजये अजीजयावहि अजीजयामहि। आशीर्लिङ्गि लृङ् लकारे परस्मैपदपक्षे अजाययिष्यत् अजाययिष्यताम् अजाययिष्यन् अजाययिष्यः अजाययिष्यतम् अजाययिष्यत अजाययिष्यम् अजाययिष्याव अजाययिष्याम आत्मनेपदपक्षे अजाययिष्यत अजाययिष्येताम् अजाययिष्यन्त अजाययिष्यथाः अजाययिष्येथाम् अजाययिष्यध्वम् अजाययिष्ये अजाययिष्यावहि अजाययिष्यामहि इति जी धातोः रूपाणि अण्यन्तानि भवन्ति। अग्रे भाषार्थकेषु धातुः दृश्यते ची इति। अत्र अपि णिचि परतः अजन्तस्य अङ्गस्य वृद्धौ आयादेशे च सति चायि इति धातुः भवति। लटि परस्मैपदपक्षे चाययति चाययतः चाययन्ति चाययसि चाययथः चाययथ चाययामि चाययावः चाययामः आत्मनेपदपक्षे चाययते चाययेते चाययन्ते चाययसे चाययेथे चाययध्वे चायये चाययावहे चाययामहे। लिटि परस्मैपदपक्षे चाययाञ्चकार चाययाञ्चक्रतुः चाययाञ्चक्रुः चाययाञ्चकर्थ चाययाञ्चक्रतुः चाययाञ्चक्र चाययाञ्चकार चाययाञ्चकर चाययाञ्चक्रिव चाययाञ्चक्रिम भुलिटि चाययां बभूव चाययां बभूविध चाययां बभूवथुः चाययां बभूवुः चाययां बभूविथ चाययां बभूवथुः चाययां बभूव चाययां बभूव चाययां बभूविव चाययां बभूविम। असिलिटि चाययामास चाययामासतुः चाययामासुः चाययामासिथ चाययामासथुः चाययामास चाययामास चाययामासिव चाययामासिम आत्मनेपदपक्षे चाययाञ्चक्रे चाययाञ्चक्राते चाययाञ्चक्रिरे चाययाञ्चकृषे चाययाञ्चक्राथे चाययाञ्चकृढ्वे चाययाञ्चक्रे चाययाञ्चक्रिवहे चाययाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे चाययिता चाययितारौ चाययितारः चाययितासि चाययितास्थः चाययितास्थ चाययितास्मि चाययितास्वः चाययितास्मः आत्मनेपदपक्षे चाययिता चाययितारौ चाययितारः चाययितासे चाययितासाथे चाययिताध्वे चाययिताहे चाययितास्वहे चाययितास्महे। लृटि परस्मैपदपक्षे चाययिष्यति चाययिष्यतः चाययिष्यन्ति चाययिष्यसि चाययिष्यथः चाययिष्यथ चाययिष्यामि चाययिष्यावः चाययिष्यामः आत्मनेपदपक्षे चाययिष्यते चाययिष्येते चाययिष्यन्ते चाययिष्यसे चाययिष्येथे चाययिष्यध्वे चाययिष्ये चाययिष्यावहे चाययिष्यामहे। लोटि परस्मैपदपक्षे चाययतु चाययतात् चाययतां चाययन्तु चाययस्व चाययेथां चाययध्वं नैव
चायय चाययतात चाययतं चाययत इति मध्यमपुरुषः। चाययानि चाययाव चाययाम आत्मनेपदपक्षे। चाययतां चाययेतां चाययन्तां चाययस्व चाययेतां चाययध्वं चाययै चाययावहै चाययामहि लङि परस्मैपदपक्षे। अचाययत् अचाययताम् अचाययन् अचाययः अचाययतम् अचाययत अचाययम् अचाययाव अचाययाम आत्मनेपदपक्षे। अचाययत अचाययेताम् अचाययन्त अचाययथाः अचाययेथाम् अचाययध्वम् अचायये अचाययावहि अचाययामहि विधिलिङि परस्मैपदपक्षे। चाययेत् चाययेतां चाययेयुः चाययेः चाययेतं चाययेत चाययेयं चाययेव चाययेम आत्मनेपदपक्षे। चाययेत चाययेयातां चाययेरन् चाययेथाः चाययेयाथां चाययेध्वं चाययेय चाययेवहि चाययेमहि आशीलिङि परस्मैपदपक्षे। चाय्यात् चाय्यास्तां चाय्यासुः चाय्याः चाय्यास्तं चाय्यास्त चाय्यासं चाय्यास्व चाय्यास्म आत्मनेपदपक्षे। चाययीषीष्ट चाययीषीयास्तां चाययीषीरन् चाययीषीष्ठाः चाययीषीयास्तां चाययीषीढ्वं चाययीषीय चाययीषीवहि चाययीषीमहि ततः लुङि परस्मैपदपक्षे। अचीचयत् अचीचयताम् अचीचयन् अचीचयः अचीचयतम् अचीचयत अचीचयम् अचीचयाव अचीचयाम आत्मनेपदपक्षे। अचीचयत अचीचयेताम् अचीचयन्त अचीचयथाः अचीचयेथाम् अचीचयध्वम् अचीचये अचीचयावहि अचीचयामहि लृङि परस्मैपदपक्षे। अचाययिष्यत् अचाययिष्यताम् अचाययिष्यन् अचाययिष्यः अचाययिष्यतम् अचाययिष्यत अचाययिष्यम् अचाययिष्याव अचाययिष्याम आत्मनेपदपक्षे। अचाययिष्यत अचाययिष्येताम् अचाययिष्यन्त अचाययिष्यथाः अचाययिष्येथाम् अचाययिष्यध्वम् अचाययिष्ये अचाययिष्यावहि अचाययिष्यामहि इति चि इति धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते रघि इति। अत्र णिचि नुमि च सति रङ्घि इति धातुः भवति। अस्य लटि परस्मैपदपक्षे। रङ्घयति रङ्घयतः रङ्घयन्ति रङ्घयसि रङ्घयथः रङ्घयथ रङ्घयामि रङ्घयावः रङ्घयामः आत्मनेपदपक्षे। रङ्घयते रङ्घयेते रङ्घयन्ते रङ्घयसे रङ्घयेथे रङ्घयध्वे रङ्घये रङ्घयावहे रङ्घयामहे लिटि परस्मैपदपक्षे। रङ्घयाञ्चकार रङ्घयाञ्चक्रतुः रङ्घयाञ्चक्रुः रङ्घयाञ्चकर्थ रङ्घयाञ्चक्रतुः रङ्घयाञ्चक्र रङ्घयाञ्चकार रङ्घयाञ्चकर रङ्घयाञ्चकृव रङ्घयाञ्चकृम भुविलिटि। रङ्घयां बभूव रङ्घयां बभूवतुः रङ्घयां बभूवुः रङ्घयां बभूविध रङ्घयां बभूवथुः रङ्घयां बभूव रङ्घयां बभूव रङ्घयां बभूविव रङ्घयां बभूविम आत्मनेपदपक्षे। क्षन्तव्यः असिलिटि रङ्घयामास रङ्घयामासतुः रङ्घयामासुः रङ्घयामासिथ रङ्घयामासतुः रङ्घयामास रङ्घयामास रङ्घयामासिव रङ्घयामासिम आत्मनेपदपक्षे। रङ्घयाञ्चक्रे रङ्घयाञ्चक्राते रङ्घयाञ्चक्रिरे रङ्घयाञ्चकृषे रङ्घयाञ्चक्राथे रङ्घयाञ्चकृड्वे रङ्घयाञ्चक्रे रङ्घयाञ्चकृवहे रङ्घयाञ्चकृमहे लुटि परस्मैपदपक्षे। रङ्घयिता रङ्घयितारौ रङ्घयितारः रङ्घयितासि रङ्घयितास्थः रङ्घयितास्था रङ्घयितास्मि रङ्घयितास्वः रङ्घयितास्मः आत्मनेपदपक्षे। रङ्घयिता रङ्घयितारौ रङ्घयितारः रङ्घयितासे रङ्घयितासाथे रङ्घयिताध्वे रङ्घयिताहे रङ्घयितास्वहे रङ्घयितास्महे ततः लृटि परस्मैपदपक्षे। रङ्घयिष्यति रङ्घयिष्यतः रङ्घयिष्यन्ति रङ्घयिष्यसि रङ्घयिष्यत्थः रङ्घयिष्यथ रङ्घयिष्यामि रङ्घयिष्यावः रङ्घयिष्यामः ततः आत्मनेपदपक्षे। रङ्घयिष्यते रङ्घयिष्येते रङ्घयिष्यन्ते रङ्घयिष्यसे रङ्घयिष्येथे रङ्घयिष्यध्वे रङ्घयिष्ये रङ्घयिष्यावहे रङ्घयिष्यामहे लोटि परस्मैपदपक्षे। रङ्घयतु रङ्घयतात् रङ्घयतां रङ्घयन्तु रङ्घय रङ्घयतात् रङ्घयतं रङ्घयत रङ्घयानि रङ्घयाव रङ्घयाम आत्मनेपदपक्षे।
रङ्घयतां रङ्घयेतां रङ्घयन्तां रङ्घयस्व रङ्घयेथां रङ्घयध्वं रङ्घयै रङ्घयावहै रङ्घयामहै। ततः लुङि परस्मैपदपक्षे अरङ्घयत् अरङ्घयताम् अरङ्घयन् अरङ्घयः अरङ्घयतम् अरङ्घयत अरङ्घयम् अरङ्घयाव अरङ्घयाम आत्मनेपदपक्षे अरङ्घयत अरङ्घयेताम् अरङ्घयन्त अरङ्घयथाः अरङ्घयेथाम् अरङ्घयध्वम् अरङ्घये अरङ्घयावहि अरङ्घयामहि। विधिलिङि परस्मैपदपक्षे रङ्घयेत् रङ्घयेतां रङ्घयेयुः रङ्घयेः रङ्घयेतं रङ्घयेत रङ्घयेयं रङ्घयेव रङ्घयेम आत्मनेपदपक्षे रङ्घयेत रङ्घयेयातां रङ्घयेरन् रङ्घयेथाः रङ्घयेयाथां रङ्घयेध्वं रङ्घयेय रङ्घयेवहि रङ्घयेमहि। आशीर्लिङि परस्मैपदपक्षे रङ्घ्यात् रङ्घ्यास्तां रङ्घ्यासुः रङ्घ्याः रङ्घ्यास्तं रङ्घ्यास्त रङ्घ्यासं रङ्घ्यास्व रङ्घ्यास्म आत्मनेपदपक्षे रङ्घयीषीष्ट रङ्घयीषीयास्तां रङ्घयीषीरन् रङ्घयीषीष्ठाः रङ्घयीषीयास्थां रङ्घयीषीध्वं रङ्घयीषीय रङ्घयीषीवहि रङ्घयीषीमहि। लुङि परस्मैपदपक्षे अररङ्घत् अररङ्घताम् अररङ्घन् अररङ्घः अररङ्घतम् अररङ्घत अररङ्घम् अररङ्घाव अररङ्घम आत्मनेपदपक्षे अररङ्घत अररङ्घेताम् अररङ्घन्त अररङ्घथाः अररङ्घेथाम् अररङ्घध्वम् अररङ्घे अररङ्घावहि अररङ्घामहि। लृङि परस्मैपदपक्षे अरङ्घयिष्यत् अरङ्घयिष्यताम् अरङ्घयिष्यन् अरङ्घयिष्यः अरङ्घयिष्यतम् अरङ्घयिष्यत अरङ्घयिष्यम् अरङ्घयिष्याव अरङ्घयिष्याम आत्मनेपदपक्षे अरङ्घयिष्यत अरङ्घयिष्येताम् अरङ्घयिष्यन्त अरङ्घयिष्यथाः अरङ्घयिष्येथाम् अरङ्घयिष्यध्वम् अरङ्घयिष्ये अरङ्घयिष्यावहि अरङ्घयिष्यामहि। इति तु करणसामर्थ्यात् णिजभावपक्षे अपि रूपाणि भवन्ति। यतो हि धातुरयम् इदित्। तत्र लटि रङ्घति रङ्घतः रङ्घन्ति रङ्घसि रङ्घतः रङ्घतः रङ्घामि रङ्घावः रङ्घामः। लिटि ररङ्घ ररङ्घतुः ररङ्घुः ररङ्घिथ ररङ्घथुः ररङ्घ ररङ्घ ररङ्घिव ररङ्घिम। लुटि रङ्घिता रङ्घितारौ रङ्घितारः रङ्घितासि रङ्घितास्थः रङ्घितास्थ रङ्घितास्मि रङ्घितास्वः रङ्घितास्मः। लृटि रङ्घिष्यति रङ्घिष्यतः रङ्घिष्यन्ति रङ्घिष्यसि रङ्घिष्यथः रङ्घिष्यथ रङ्घिष्यामि रङ्घिष्यावः रङ्घिष्यामः। लोटि रङ्घतु रङ्घतात् रङ्घतां रङ्घन्तु रङ्घरङ्घतात् रङ्घतं रङ्घत रङ्घानि रङ्घावः रङ्घामः। ततः रङ्घाणि णत्वं स्यात् खलु। लङ् अरङ्घत् अरङ्घताम् अरङ्घन् अरङ्घः अरङ्घतम् अरङ्घत अरङ्घम् अरङ्घाव अरङ्घाम। ततः लङः अनन्तरं विधिलिङ् रङ्घेत् रङ्घेतां रङ्घेयुः रङ्घेः रङ्घेतं रङ्घेत रङ्घेयं रङ्घेव रङ्घेम। आशीर्लिङि रङ्घ्यात् रङ्घ्यास्तां रङ्घ्यासुः रङ्घ्याः रङ्घ्यास्तं रङ्घ्यास्त रङ्घ्यासं रङ्घ्यास्व रङ्घ्यास्म। लुङि अरङ्घीत् अरङ्घिष्टाम् अरङ्घिषुः अरङ्घीः अरङ्घिष्टम् अरङ्घिष्ट अरङ्घिषम् अरङ्घिष्व अरङ्घिष्म। लृङि अरङ्घिष्यत् अरङ्घिष्यताम् अरङ्घिष्यन् अरङ्घिष्यः अरङ्घिष्यतम् अरङ्घिष्यत अरङ्घिष्यम् अरङ्घिष्याव अरङ्घिष्यामः। इति रघिधातोः रूपाणि भवन्ति। अग्रिमः भाषार्थकः धातुः वर्तते लघि इति। अत्रापि णिचि नुमि च सति लङ्घि इति धातुः भवति। अतः अपि च णिच् पक्षे णिजभावपक्षे उभयथापि रूपाणि भवन्ति। आदौ णिच् पक्षे कथयामः। तत्र लटि परस्मैपदपक्षे लङ्घयति लङ्घयतः लङ्घयन्ति लङ्घयसि लङ्घयथः लङ्घयथ लङ्घयामि लङ्घयावः लङ्घयामः। आत्मनेपदपक्षे लङ्घयते लङ्घयेते लङ्घयन्ते लङ्घयसे लङ्घयेथे लङ्घयध्वे लङ्घये लङ्घयावहे लङ्घयामहे। लिटि परस्मैपदपक्षे लङ्घयाञ्चकार लङ्घयाञ्चक्रतुः लङ्घयाञ्चक्रुः लङ्घयाञ्चकर्थ लङ्घयाञ्चक्रतुः लङ्घयाञ्चक्र लङ्घयाञ्चकार लङ्घयाञ्चक्र लङ्घयाञ्चकृव लङ्घयाञ्चकृम। भुवि लिटि लङ्घयां बभूव लङ्घयां बभूवतुः लङ्घयां बभूवुः
लङ्घयां बभूविथ लङ्घयां बभूवधूः लङ्घयां बभूव लङ्घयां बभूव लङ्घयां बभूविव लङ्घयां बभूविम असिलिटि लङ्घयामास लङ्घयामासतुः लङ्घयामासुः लङ्घयामासिथ लङ्घयामासथुः लङ्घयामास लङ्घयामास लङ्घयामासिव लङ्घयामासिम लुटि लिटि आत्मनेपदपक्षे लङ्घयाञ्चकार लङ्घयाञ्चक्रतुः लङ्घयाञ्चक्रुः लङ्घयाञ्चकर्थ लङ्घयाञ्चक्रतुः लङ्घयाञ्चक्र लङ्घयाञ्चकार लङ्घयाञ्चक्रुव लङ्घयाञ्चकृम लुटि परस्मैपदपक्षे लङ्घयिता लङ्घयितारौ लङ्घयितारः लङ्घयितासि लङ्घयितास्थः लङ्घयितास्थ लङ्घयितास्मि लङ्घयितास्वः लङ्घयितास्मः आत्मनेपदपक्षे लङ्घयिता लङ्घयितारौ लङ्घयितारः लङ्घयितासे लङ्घयिताद्वे लङ्घयिताहे पुनः वदामि मध्यमपुरुषं लङ्घयितासे लङ्घयितासाथे लङ्घयिताद्वे लङ्घयिताहे लङ्घयितास्वहे लङ्घयितास्महे ततः लृडि परस्मैपदपक्षे लङ्घयिष्यति लङ्घयिष्यतः लङ्घयिष्यन्ति लङ्घयिष्यसि लङ्घयिष्यथः लङ्घयिष्यथः लङ्घयिष्यामि लङ्घयिष्यावः लङ्घयिष्यामः आत्मनेपदपक्षे लङ्घयिष्यते लङ्घयिष्येते लङ्घयिष्यन्ते लङ्घयिष्यसे लङ्घयिष्येथे लङ्घयिष्यद्वे लङ्घयिष्ये लङ्घयिष्यावहे लङ्घयिष्यामहे ततः लोटि परस्मैपदपक्षे लङ्घयतु लङ्घयतात् लङ्घयतं लङ्घयन् लङ्घयतां लङ्घयन्तु लङ्घय लङ्घयतात् लङ्घयतं लङ्घयत लङ्घयानि लङ्घयाव लङ्घयाम आत्मनेपदपक्षे लङ्घयतां लङ्घयेतां लङ्घयन्तां लङ्घयस्व लङ्घयेथां लङ्घयध्वं लङ्घयै लङ्घयावहै लङ्घयामहै ततः लङि परस्मैपदपक्षे अलङ्घयत् अलङ्घयताम् अलङ्घयन् अलङ्घयः अलङ्घयतम् अलङ्घयत अलङ्घयम् अलङ्घयाव अलङ्घयाम आत्मनेपदपक्षे अलङ्घयत अलङ्घयेताम् अलङ्घयन्त अलङ्घयथाः अलङ्घयेथाम् अलङ्घयध्वम् अलङ्घये अलङ्घयावहि अलङ्घयामहि विधिलिङ्गि परस्मैपदपक्षे लङ्घयेत लङ्घयेतां लङ्घयेयुः लङ्घयेः लङ्घयेतं लङ्घयेत लङ्घयेयं लङ्घयेव लङ्घयेम आत्मनेपदपक्षे लङ्घयेता लङ्घयेयातां लङ्घयेरन् लङ्घयेथाः लङ्घयेयाथां लङ्घयेध्वं लङ्घयेय लङ्घयेवहि लङ्घयेमहि ततः आशीर्लिङ्गि परस्मैपदपक्षे लङ्घ्यात् लङ्घ्यास्तां लङ्घ्यासुः लङ्घ्याः लङ्घ्यास्तं लङ्घ्यास्त लङ्घ्यासं लङ्घ्यास्व लङ्घ्यास्म आत्मनेपदपक्षे लङ्घयीषीष्ट लङ्घयीषीयास्तां लङ्घयीषीरन् लङ्घयीषीष्ठाः लङ्घयीषीयास्तां लङ्घयीषीढ्वं लङ्घयीषीय लङ्घयीषीवहि लङ्घयीषीमहि ततः लुङि परस्मैपदपक्षे अललङ्घत् अललङ्घताम् अललङ्घन् अललङ्घः अललङ्घतम् अललङ्घत अललङ्घम् अललङ्घाव अललङ्घाम आत्मनेपदपक्षे अललङ्घत अललङ्घेताम् अललङ्घन्त अललङ्घथाः अललङ्घेताम् अललङ्घध्वम् अललङ्घे अललङ्घावहि अललङ्घामहि लृङि परस्मैपदपक्षे अलङ्घयिष्यत् अलङ्घयिष्यताम् अलङ्घयिष्यन् अलङ्घयिष्यः अलङ्घयिष्यतम् अलङ्घयिष्यथ अलङ्घयिष्यम् अलङ्घयिष्याव अलङ्घयिष्याम आत्मनेपदपक्षे अलङ्घयिष्यत अलङ्घयिष्येताम् अलङ्घयिष्यन्त अलङ्घयिष्यथाः अलङ्घयिष्येथाम् अलङ्घयिष्यध्वम् अलङ्घयिष्ये अलङ्घयिष्यावहि अलङ्घयिष्यामहि ततः निजभावपक्षे लटि लङ्घति लङ्घतः लङ्घन्ति लङ्घसि लङ्घतः लङ्घथ लङ्घामि लङ्घावः लङ्घामः लिटि ललङ्घ ललङ्घतुः ललङ्घुः ललङ्घिथ ललङ्घथुः ललङ्घ ललङ्घ ललङ्घिव ललङ्घिम लुटि लङ्घिता लङ्घितारौ लङ्घितारः लङ्घितासि लङ्घितास्थः लङ्घितास्थ लङ्घितास्मि लङ्घितास्वः लङ्घितास्मः लृटि लङ्घिष्यति लङ्घिष्यतः लङ्घिष्यन्ति लङ्घिष्यसि लङ्घिष्यथः लङ्घिष्यथ लङ्घिष्यामि लङ्घिष्यावः लङ्घिष्यामः लोटि लङ्घतु लङ्घतात् लङ्घतां लङ्घन्तु लङ्घलङ्घतात् लङ्घतं लङ्घत लङ्घानि लङ्घाव लङ्घाम लङि अलङ्घत् अलङ्घताम् अलङ्घन् अलङ्घः अलङ्घतम् अलङ्घत अलङ्घम् अलङ्घाव अलङ्घाम विधिलिङि लङ्घेत लङ्घेतां लङ्घेयुः लङ्घेः लङ्घेतं लङ्घेत लङ्घेयं लङ्घेव लङ्घेम आशीलिङि
लङ्घ्यात् लङ्घ्यास्तां लङ्घ्यासुः लङ्घ्याः लङ्घ्यास्तं लङ्घ्यास्ता लङ्घ्यासं लङ्घ्यास्व लङ्घ्यास्म लुङि अलङ्घीत् अलङ्घिष्टाम् अलङ्घिषुः अलङ्घीः अलङ्घिष्टम् अलङ्घिष्टा अलङ्घिषम् अलङ्घिष्व अलङ्घिष्म लृङि अलङ्घिष्यत् अलङ्घिष्यताम् अलङ्घिष्यन् अलङ्घिष्यः अलङ्घिष्यतम् अलङ्घिष्यता अलङ्घिष्यम् अलङ्घिष्याव अलङ्घिष्याम। ततः अग्रिमः भाषार्थकः धातुः भवति अहि इति। अयमपि इदिदेव वर्तते। अत्रापि णिचिनुमि अङ्हि इति धातुः णिन्तः भवति। तत्र लुङ् लृङ्षु आडजादीनाम् आडश्च इति स्मर्तव्यं। लटि परस्मैपदपक्षे अङ्हयति अङ्हयतः अङ्हयन्ति अङ्हयसि अङ्हयथः अङ्हयथ अङ्हयामि अङ्हयावः अङ्हयामः नुमः अनुस्वारः भवति इति अपि अत्र स्मर्तव्यम्। आत्मनेपदपक्षे अङ्हयते अङ्हयेते अङ्हयन्ते अङ्हयसे अङ्हयेथे अङ्हयध्वे अङ्हये अङ्हयावहे अङ्हयामहे। लीटि परस्मैपदपक्षे अङ्हयाञ्चकार अङ्हयाञ्चक्रतुः अङ्हयाञ्चक्रुः अङ्हयाञ्चकर्थ अङ्हयाञ्चक्रतुः अङ्हयाञ्चक्र अङ्हयाञ्चकार अङ्हयाञ्चक्र अङ्हयाञ्चक्रुव अङ्हयाञ्चकृम। भुविलिटि अङ्हयां बभूव अङ्हयां बभूवतुः अङ्हयां बभूवुः अङ्हयां बभूविथ अङ्हयां बभूवतुः अङ्हयां बभूव अङ्हयां बभूव अङ्हयां बभूविव अङ्हयां बभूविम। असिलिटि अङ्हयामास अङ्हयामासतुः अङ्हयामासुः अङ्हयामासिथ अङ्हयामासथुः अङ्हयामास अङ्हयामास अङ्हयामासिव अङ्हयामासिम। आत्मनेपदपक्षे अङ्हयाञ्चक्रे अङ्हयाञ्चक्राते अङ्हयाञ्चक्रिरे अङ्हयाञ्चकृषे अङ्हयाञ्चक्राथे अङ्हयाञ्चकृढ्ढे अङ्हयाञ्चक्रे अङ्हयाञ्चकृवहे अङ्हयाञ्चकृमहे। लुटि परस्मैपदपक्षे अङ्हयिता अङ्हयितारौ अङ्हयितारः अङ्हयितासि अङ्हयितास्तः अङ्हयितास्थ अङ्हयितास्मि अङ्हयितास्वः अङ्हयितास्मः। आत्मनेपदपक्षे अङ्हयिता अङ्हयितारौ अङ्हयितारः अङ्हयितासे अङ्हयितासाथे अङ्हयिताध्वे अङ्हयिताहे अङ्हयिताध्वे अङ्हयितास्वहे अङ्हयितास्महे। लृटि परस्मैपदपक्षे अङ्हयिष्यति अङ्हयिष्यतः अङ्हयिष्यन्ति अङ्हयिष्यसि अङ्हयिष्यथः अङ्हयिष्यथ अङ्हयिष्यामि अङ्हयिष्यावः अङ्हयिष्यामः। आत्मनेपदपक्षे अङ्हयिष्यते अङ्हयिष्यन्ते अङ्हयिष्येते अङ्हयिष्यन्ते अङ्हयिष्यसे अङ्हयिष्येथे अङ्हयिष्यध्वे अङ्हयिष्ये अङ्हयिष्यावहे अङ्हयिष्यामहे। ततः लोटि परस्मैपदपक्षे अङ्हयतु अङ्हयतात् अङ्हयताम् अङ्हयन्तु अङ्हयः अङ्हयतम् अङ्हयः अङ्हयतात् अङ्हयतम् अङ्हयत अङ्हयानि अङ्हयाव अङ्हयाम। आत्मनेपदपक्षे अङ्हयताम् अङ्हयेताम् अङ्हयन्ताम् अङ्हयस्व अङ्हयेथाम् अङ्हयध्वम् अङ्हयै अङ्हयावहै अङ्हयामहै। लङि परस्मैपदपक्षे अङ्हयत् अङ्हयताम् अङ्हयन् अङ्हयः अङ्हयतम् अङ्हयत अङ्हयम् अङ्हयाव अङ्हयाम। आत्मनेपदपक्षे अङ्हयता अङ्हयेताम् अङ्हयन्त अङ्हयथाः अङ्हयेथाम् अङ्हयध्वम् अङ्हये अङ्हयावहि अङ्हयामहि। विधिलिङि परस्मैपदपक्षे अङ्हयेत् अङ्हयेताम् अङ्हयेयुः अङ्हयेः अङ्हयेतम् अङ्हयेत अङ्हयेयम् अङ्हयेव अङ्हयेम। आत्मनेपदपक्षे अङ्हयेत अङ्हयेयाताम् अङ्हयेरन् अङ्हयेथाः अङ्हयेयाथाम् अङ्हयेध्वम् अङ्हयेय अङ्हयेवहि अङ्हयेमहि। ततः आशीलिङि परस्मैपदपक्षे अङ्ह्यात् अङ्ह्यास्ताम् अङ्ह्यासुः अङ्ह्याः अङ्ह्यास्तम् अङ्ह्यास्त अङ्ह्यासम् अङ्ह्यास्व अङ्ह्यास्म। आत्मनेपदपक्षे
अंहयिषीष्ट अंहयिषीयास्ताम् अंहयिषीरन् अंहयिषीष्ठाः अंहयिषीयास्थाम् अंहयिषीढ्वम् अंहयिषीय अंहयिषीवहि अंहयिषीमहि। ततः लुङि परस्मैपदपक्षे तत्र द्वित्वादिकार्यं कृत्वा अभ्यासादिकार्यं कृत्वा आञ्जिहत् आञ्जिहताम् आञ्जिहन् आञ्जिहः आञ्जिहतम् आञ्जिहत आञ्जिहम् आञ्जिहाव आञ्जिहाम। तदेव एकाचोदये प्रथमस्य अजादेर्द्वितीयस्य इत्यादिकं सर्वं समर्थव्यम्। अभ्यासस्य तत्र कुत्वं जष्ठुम् इत्यादिकं सर्वं द्रष्टव्यम्। आत्मनेपदपक्षे आञ्जिहत आञ्जिहेताम् आञ्जिहन्त आञ्जिहथाः आञ्जिहेथाम् आञ्जिहध्वम् आञ्जिहे आञ्जिहावहि आञ्जिहामहि। ततः लृङि परस्मैपदपक्षे आंहयिष्यत् आंहयिष्यताम् आंहयिष्यन् आंहयिष्यः आंहयिष्यतम् आंहयिष्यत आंहयिष्यम् आंहयिष्याव आंहयिष्याम। आत्मनेपदपक्षे आंहयिष्यत आंहयिष्येताम् आंहयिष्यन्त आंहयिष्यथाः आंहयिष्येथाम् आंहयिष्यध्वम् आंहयिष्ये आंहयिष्यावहि आंहयिष्यामहि। ततः निजभावपक्षे लटि अंहति अंहतः अंहन्ति अंहसि अंहथः अंहथ अंहामि अंहावः अंहामः। लिटि तस्मान् नुडिद्विहलः इति स्मर्तव्यम्। आनंह आनंहतुः आनंहुः आनंहिथ आनंहथुः आनंह आनंह आनंहिव आनंहिम। लुटि अंहिता अंहितारौ अंहितारः अंहितासि अंहितास्तः अंहितास्था अंहितास्मि अंहितास्वः अंहितास्मः। ततः लृटि अंहिष्यति अंहिष्यतः अंहिष्यन्ति अंहिष्यसि अंहिष्यथः अंहिष्यथ अंहिष्यामि अंहिष्यावः अंहिष्यामः। लोटि अंहतु अंहतात् अंहताम् अंहन्तु अंह अंहतात् अंहतम् अंहता अंहानि अंहाव अंहाम। लङि आंहत् आंहताम् आंहन् आंहः आंहतम् आंहत आंहम् आंहाव आंहाम। विधिलिङि अंहेत् अंहेताम् अंहेयुः अंहेः अंहेतम् अंहेत अंहेय अंहेव अंहेम। आशीलिङि अंह्यात् अंह्यास्ताम् अंह्यासुः अंह्याः अंह्यास्तम् अंह्यास्त अंह्यासम् अंह्यास्व अंह्यास्म। लुङि आंहीत् आंहिष्टाम् आंहिषुः आंहीः आंहिष्टम् आंहिष्ट आंहिषम् आंहिष्व आंहिष्म। लृङि आंहिष्यत् आंहिष्यताम् आंहिष्यन् आंहिष्यः आंहिष्यतम् आंहिष्यत आंहिष्यम् आंहिष्याव आंहिष्याम। अग्रिमः इति इमानि रूपाणि अहि इति धातोः अग्रिमः धातुः दृश्यते मूले रहि इति। अत्रापि इणिचि नुमि नुमः अनुस्वारे च सति रङ्हि इति धातुः सिद्धः भवति। अस्य इणिच् पक्षे आदौ रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे रङ्हयति रङ्हयतः रङ्हयन्ति रङ्हयसि रङ्हयथः रङ्हयथ रङ्हयामि रङ्हयावः रङ्हयामः। आत्मनेपदपक्षे रङ्हयते रङ्हयेते रङ्हयन्ते रङ्हयसे रङ्हयेथे रङ्हयत्थे रङ्हये रङ्हयावहे रङ्हयामहे। ततः लिटि परस्मैपदपक्षे रङ्हयाञ्चकार रङ्हयाञ्चक्रतुः रङ्हयाञ्चक्रुः रङ्हयां चकर्थ रङ्हयाञ्चक्रतुः रङ्हयाञ्चक्र रङ्हयाञ्चकार रङ्हयाञ्चकर रङ्हयाञ्चक्रुव रङ्हयाञ्चक्रुम। भुविलिटि रंहयां बभूव रंहयां बभूविध रंहयां बभूवतुः रंहयां बभूव रंहयां बभूविध रंहयां बभूवतुः रंहयां बभूव रंहयां बभूव रंहयां बभूविव रंहयां बभूविम। असिलिटि रंहयामास रंहयामासतुः रंहयामासुः रंहयामासथुः रंहयामासिथ रंहयामासथुः रंहयामास रंहयामास रंहयामासिव रंहयामासिम। ततः
अग्रे आत्मनेपदपक्षे रंहयान् चक्रे रंहयान् चक्राते रंहयान् चक्रिरे रंहयान् चकृषे रंहयान् चक्राथे रंहयान् चक्रिढ्ढे रंहयान् चक्रे रंहयान् चक्रिवहे रंहयान् चक्रिमहे। ततः लुटि परस्मैपदपक्षे एवं लुटि परस्मैपदपक्षे रंहयिता रंहयितारौ रंहयितारः रंहयितासि रंहयितास्तः रंहयितास्था रंहयितास्मि रंहयितास्वः रंहयितास्मः। आत्मनेपदपक्षे रंहयिता रंहयितारौ रंहयितारः रंहयितासे रंहयितासाथे रंहयिताध्वे रंहयिताहे रंहयितास्वहे रंहयितास्महे। ततः लृटि परस्मैपदपक्षे रंहयिष्यति रंहयिष्यतः रंहयिष्यन्ति रंहयिष्यसि रंहयिष्यथः रंहयिष्यथ रंहयिष्यामि रंहयिष्यावः रंहयिष्यामः। आत्मनेपदपक्षे रंहयिष्यते रंहयिष्येते रंहयिष्यन्ते रंहयिष्यसे रंहयिष्येथे रंहयिष्यध्वे रंहयिष्ये रंहयिष्यावहे रंहयिष्यामहे। ततः लोटि परस्मैपदपक्षे रंहयतु रंहयतात रंहयतां रंहयन्तु रंहय रंहयतात रंहयतं रंहयत रंहयाणि रंहयाव रंहयाम अणत्वं भविष्यति अत्र। ततः आत्मनेपदपक्षे रंहयतां रंहयेतां रंहयन्तां रंहयस्व रंहयेथां रंहयद्धं रंहयै रंहयावहै रंहयामहै। लङि परस्मैपदपक्षे अरंहयत् अरंहयताम् अरंहयन् अरंहयः अरंहयतम् अरंहयत अरंहयम् अरंहयाव अरंहयाम। आत्मनेपदपक्षे अरंहयत अरंहयेताम् अरंहयद्धम् अरंहयत्थाः अरंहयेथाम् अरंहयध्वम्। क्षन्तव्य पुनः वदामि अरंहयत अरंहयेताम् अरंहयन्त अरंहयथाः अरंहयेथाम् अरंहयध्वम् अरंहये अरंहयावहि अरंहयामहि। विधिलिङि परस्मैपदपक्षे रंहयेत् रंहयेतां रंहयेयुः रंहयेः रंहयेतं रंहयेत रंहयेयं रंहयेव रंहयेम। आत्मनेपदपक्षे रंहयेत रंहयेयातां रंहयेरन् रंहयेथाः रंहयेयाथां रंहयेध्वं रंहयेय रंहयेवहि रंहयेमहि। ततः आशीलिङि परस्मैपदपक्षे रंहयात् रंहयास्तां रंहयासुः रंहयाः रंहयास्तं रंहयास्ता रंहयासं रंहयास्व रंहयास्म। आशीलिङि रंहयिषीष्ट रंहयिषीयास्तां रंहयिषीरन् रंहयिषीष्ठाः रंहयिषीयास्तां रंहयिषीढ्वं रंहयिषीय रंहयिषीवहि रंहयिषीमहि। ततः लुङि परस्मैपदपक्षे अररंहत् अररंहताम् अररंहन् अररंहः अररंहतम् अररंहत अररंहुं अररंहाव अररंहाम। आत्मनेपदपक्षे अररंहत अररंहेताम् अररंहन्त अररंहथाः अररंहेथाम् अररंहध्वम् अररंहे अररंहावहि अररंहामहि। ततः लृङि परस्मैपदपक्षे अरंहयिष्यत् अरंहयिष्यताम् अरंहयिष्यन् अरंहयिष्यः अरंहयिष्यतम् अरंहयिष्यत अरंहयिष्यम् अरंहयिष्याव अरंहयिष्याम। आत्मनेपदपक्षे अरंहयिष्यत अरंहयिष्येताम् अरंहयिष्यन् अरंहयिष्यन्त अरंहयिष्यथाः अरंहयिष्येथाम् अरंहयिष्यध्वम् अरंहयिष्ये अरंहयिष्यावहि अरंहयिष्यामहि इति लृङि रूपाणि भवन्ति। निजभावपक्षे लटि रंहति रंहतः रंहन्ति रंहसि रंहथः रंहथ रंहामि रंहावः रंहामः। लिटि ररंह ररंहतुः ररंहुः ररंहिथ ररंहथुः ररंह ररंह ररंहिव ररंहिम। ततः लुटि रंहिता रंहितारौ रंहितारः रंहितासि रंहितास्थः रंहितास्था रंहितास्मि रंहितास्वः रंहितास्मः इति लुटि। लृटि रंहिष्यति रंहिष्यतः रंहिष्यन्ति रंहिष्यसि रंहिष्यथः रंहिष्यथ रंहिष्यामि रंहिष्यावः रंहिष्यामः। लोटि रंहतु रंहतात् रंहन्तु रंह रंहतात्
रंहतं रंहता रंहाणि रंहाव रंहाम अणत्वं भविष्यति एकवचने। अस्तु लङि अरंहत् अरंहताम् अरंहम् अरंहः अरंहतम् अरंहता अरंहम् अरंहाव अरंहाम। विधिलिङि रंहेत् रंहेतां रंहेयुः रंहेः रंहेतं रंहेता रंहेयं रंहेव रंहेम। आश्रिलिङि रंह्यात् रंह्यास्तां रंह्यासुः रंह्याः रंह्यास्तं रंह्यास्ता रंह्यासं रंह्यास्व रंह्यास्म। लुङि अरंहीत् अरंहिष्टाम् अरंहिषुः अरंहीः अरंहिष्टम् अरंहिष्टा अरंहिषम् अरंहिष्व अरंहिष्म। लृङि अरंहिष्यत् अरंहिष्यताम् अरंहिष्यन् अरंहिष्यः अरंहिष्यतम् अरंहिष्यता अरंहिष्यम् अरंहिष्याव अरंहिष्याम। अग्रिमः भाषार्थकः धातुः वर्तते महि इति। णिचि नुमि नुमः अनुस्वारे च सति मंहि इति धातुः अत्र सम्पन्नः भवति। णिज् पक्षे आदौ रूपाणि वदामः। तत्र लटिपरस्मैपदपक्षे मंहयति मंहयतः मंहयन्ति मंहयसि मंहयथः मंहयथा मंहयामि मंहयावः मंहयामः। आत्मनेपदपक्षे मंहयते मंहयेते मंहयन्ते मंहयसे मंहयेथे मंहयध्वे मंहये मंहयावहे मंहयामहे। लृटिपरस्मैपदपक्षे मंहयाञ्चकार मंहयाञ्चक्रतुः मंहयाञ्चक्रुः मंहयाञ्चकर्थ मंहयाञ्चक्रतुः मंहयाञ्चक्र मंहयाञ्चकार मंहयाञ्चक्र मंहयाञ्चकृव मंहयाञ्चकृम। ततः भुविलिटि मंहयां बभूव मंहयां बभूवतुः मंहयां बभूवुः मंहयां बभूविथ मंहयां बभूवथुः मंहयां बभूव मंहयां बभूव मंहयां बभूविव मंहयां बभूविम। असिलिटि मंहयामास मंहयामासतुः मंहयामासुः मंहयामासिथ मंहयामासथुः मंहयामास मंहयामास मंहयामासिव मंहयामासिम। आत्मनेपदपक्षे मंहयाञ्चक्रे मंहयाञ्चक्राते मंहयाञ्चक्रिरे मंहयाञ्चक्रुषे मंहयाञ्चक्राथे मंहयाञ्चक्रुड्वे मंहयाञ्चक्रे मंहयाञ्चक्रिवहे मंहयाञ्चक्रिमहे। ततः अग्रे लुटिपरस्मैपदपक्षे मंहिता मंहयिता मंहयितारु मंहयितारः मंहयितासि मंहयितास्थः मंहयितास्था मंहयितास्मि मंहयितास्वः मंहयितास्मः। आत्मनेपदपक्षे मंहयिता मंहयितारु मंहयितारः मंहयितासे मंहयितास्व तासाथे मंहयिताध्वे मंहयिताहे मंहयितास्वहे मंहयितास्महे। लृटिपरस्मैपदपक्षे मंहयिष्यति मंहयिष्यतः मंहयिष्यन्ति मंहयिष्यसि मंहयिष्यथः मंहयिष्यथा मंहयिष्यामि मंहयिष्यावः मंहयिष्यामः। आत्मनेपदपक्षे मंहयिष्यते मंहयिष्येते मंहयिष्यन्ते मंहयिष्यसे मंहयिष्येथे मंहयिष्यध्वे मंहयिष्ये मंहयिष्यावहे मंहयिष्यामहे। ततः लोटिपरस्मैपदपक्षे मंहयतु मंहयतां मंहयन्तु मंहयतु मंहयतात् मंहयतां मंहयन्तु मंहय मंहयतात् मंहयतं मंहयत मंहयानि मंहयाव मंहयाम। आत्मनेपदपक्षे मंहयतां मंहयेतां मंहयन्तां मंहयस्व मंहयेथां मंहयध्वं मंहयै मंहयावहै मंहयामहि। ततः लङि परस्मैपदपक्षे अमंहयत् अमंहयेताम् अमंहयत् अमंहयताम् अमंहयन् अमंहयथाः अमंहयेथाम् अमंहयध्वम् अमंहये क्षन्तव्य अमंहयत् अमंहयः मध्यमपुरुषे पुनः वदामि अमंहयः अमंहयतम् अमंहयत अमंहयम् अमंहयाव अमंहयाम। आत्मनेपदपक्षे अमंहयत अमंहयेताम् अमंहयन्त अमंहयथाः अमंहयेथाम् अमंहयध्वम् अमंहये अमंहयावहि अमंहयामहि। ततः विधिलिङि परस्मैपदपक्षे मंहयेत् मंहयेतां मंहयेयुः मंहयेः मंहयेतं मंहयेत मंहयेयं मंहयेव मंहयेम। आत्मनेपदपक्षे
मंहयेता मंहयेयातां मंहयेरन् मंहयेथाः मंहयेयाथां मंहयेध्वं मंहयेय मंहयेवहि मंहयेमहि। तदा आशीलिङ्गे परस्मैपदपक्षे मंहयात् मंहयास्तां मंहयासुः मंहयाः मंहयास्तुं मंहयास्ता मंहयासं मंहयास्व मंहयास्मा। आत्मनेपदपक्षे मंहयीषीष्ट मंहयीषीयास्तां मंहयीषीरन् मंहयीषीष्ठाः मंहयीषीयास्थां मंहयीषीध्वं मंहयीषीय मंहयीषीवहि मंहयीषीमहि। लुङः परस्मैपदपक्षे अममंहत् अममंहताम् अममंहन् अममंहः अममंहतम् अममंहता अममंहम् अममंहाव अममंहाम। आत्मनेपदपक्षे अममंहता अममंहेताम् अममंहन्त अममंहथाः अममंहेथाम् अममंहध्वम् अममंहे अममंहावहि अममंहामहि। ततः लृटि परस्मैपदपक्षे अमंहयिष्यत् अमंहयिष्यताम् अमंहयिष्यन् अमंहयिष्यः अमंहयिष्यतम् अमंहयिष्यत अमंहयिष्यम् अमंहयिष्याव अमंहयिष्याम। आत्मनेपदपक्षे अमंहयिष्यता अमंहयिष्येताम् अमंहयिष्यन्त अमंहयिष्यथाः अमंहयिष्येथाम् अमंहयिष्यध्वम् अमंहयिष्ये अमंहयिष्यावहि अमंहयिष्यामहि। निजभावपक्षे मंहति मंहतः मंहन्ति मंहसि मंहथः मंहथ मंहामि मंहावः मंहामः। लिटि ममं ममंह ममंहतुः ममंहुः ममंहिथ ममंहथुः ममंह ममंहिव ममंहिव ममंहिम। लुटि मंहिता मंहितारो मंहितारः मंहितासि मंहितास्थः मंहितास्थ मंहितास्मि मंहितास्वः मंहितास्मः। इति लुटि लृटि मंहिष्यति मंहिष्यतः मंहिष्यन्ति मंहिष्यसि मंहिष्यथः मंहिष्यथ मंहिष्यामि मंहिष्यावः मंहिष्यामः। लोटि मंहतु मंहतात् मंहतां मंहन्तु मंह मंहतात् मंहन् मंहतं मंहत मंहानि मंहाव मंहाम। लङि अमंहत् अमंहताम् अमंहन् अमंहः अमंहतम् अमंहत अमंहम् अमंहाव अमंहाम। विधिलिङि मंहेत् मंहेतां मंहेयुः मंहेः मंहेतं मंहेत मंहेयं मंहेव मंहेम। आशीलिङि मंह्यात् मंह्यास्तां मंह्यासुः मंह्याः मंह्यास्तं मंह्यास्ता मंह्यासं मंह्यास्व मंह्यास्म। लुङि अमंहीत् अमंहिष्टाम् अमंहिषुः अमंहीः अमंहिष्टम् अमंहिष्ट अमंहिषम् अमंहिष्व अमंहिष्म। लृङि अमंहिष्यत् अमंहिष्यताम् अमंहिष्यन् अमंहिष्यः अमंहिष्यतम् अमंहिष्यत अमंहिष्यम् अमंहिष्याव अमंहिष्याम। इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः भवति भाषार्थकः एव लडि इति नुमि णिचि नुमि लण्डि इति धातुः अत्र सम्पन्नः भवति। अस्य लटि परस्मैपदपक्षे णिचः पक्षे लण्डयति लण्डयतः लण्डयन्ति लण्डयसि लण्डयथः लण्डयथ लण्डयामि लण्डयावः लण्डयामः। आत्मनेपदपक्षे लण्डयते लण्डयेते लण्डयन्ते लण्डयसे लण्डयेथे लण्डयध्वे लण्डये लण्डयावहे लण्डयामहे। लिटि परस्मैपदपक्षे लण्डयाञ्चकार लण्डयाञ्चक्रतुः लण्डयाञ्चक्रुः लण्डयाञ्चकर्थ लण्डयाञ्चक्रतुः लण्डयाञ्चक्र लण्डयाञ्चकार लण्डयाञ्चक्र लण्डयाञ्चकृव लण्डयाञ्चकृम। एवं किल। ततः भुवि लिटि लण्डयां बभूव लण्डयां बभूवतुः लण्डयां बभूवुः लण्डयां बभूविथ लण्डयां बभूवथुः लण्डयां बभूव लण्डयां बभूव लण्डयां बभूविव लण्डयां बभूविम। असि लिटि लण्डयामास लण्डयामासतुः लण्डयामासुः लण्डयामासिथ लण्डयामासथुः लण्डयामास लण्डयामास लण्डयामासिव लण्डयामासिम। आत्मनेपदपक्षे लण्डयाञ्चक्रे लण्डयाञ्चक्राते लण्डयाञ्चक्रिरे लण्डयाञ्चकृषे लण्डयाञ्चक्राथे लण्डयाञ्चकृड्ढे लण्डयाञ्चक्रे लण्डयाञ्चकृवहे लण्डयाञ्चकृमहे।
लुटि परस्मैपदपक्षे लण्डयिता लण्डयितारौ लण्डयितारः लण्डयितासि लण्डयितास्थः लण्डयितास्था लण्डयितास्मि लण्डयितास्वः लण्डयितास्मः आत्मनेपदपक्षे लण्डयिता लण्डयितारौ लण्डयितारः लण्डयितासे लण्डयितासाथे लण्डयिताध्वे लण्डयिताहे लण्डयितास्वहे लण्डयितास्महे लृटि परस्मैपदपक्षे लण्डयिष्यति लण्डयिष्यतः लण्डयिष्यन्ति लण्डयिष्यसि लण्डयिष्यथः लण्डयिष्यथः लण्डयिष्यामि लण्डयिष्यावः लण्डयिष्यामः आत्मनेपदपक्षे लण्डयिष्यते लण्डयिष्येते लण्डयिष्यन्ते लण्डयिष्यसे लण्डयिष्येथे लण्डयिष्यध्वे लण्डयिष्ये लण्डयिष्यावहे लण्डयिष्यामहे लोटि परस्मैपदपक्षे लण्डयतु लण्डयतात लण्डयतां लण्डयन्तु लण्डय लण्डयतात लण्डयतं लण्डयत लण्डयानि लण्डयाव लण्डयाम आत्मनेपदपक्षे लण्डयतां लण्डयेतां लण्डयन्तां लण्डयस्व लण्डयेथां लण्डयध्वं लण्डयै लण्डयावहै लण्डयामहै लङि परस्मैपदपक्षे अलण्डयत् अलण्डयताम् अलण्डयन् अलण्डयः अलण्डयतम् अलण्डयता अलण्डयम् अलण्डयाव अलण्डयाम आत्मनेपदपक्षे अलण्डयत अलण्डयेताम् अलण्डयन्त अलण्डयथाः अलण्डयेथाम् अलण्डयध्वम् अलण्डये अलण्डयावहि अलण्डयामहि विधिलिङ्गि परस्मैपदपक्षे लण्डयेत् लण्डयेतां लण्डयेयुः लण्डयेः लण्डयेतं लण्डयेत लण्डयेयं लण्डयेव लण्डयेम आत्मनेपदपक्षे लण्डयेत लण्डयेयातां लण्डयेरन् लण्डयेथाः लण्डयेयाथां लण्डयेध्वं लण्डयेय लण्डयेवहि लण्डयेमहि आशीर्लिङ्गि परस्मैपदपक्षे लण्ड्यात् लण्ड्यास्तां लण्ड्यासुः लण्ड्याः लण्ड्यास्तं लण्ड्यास्त लण्ड्यासं लण्ड्यास्व लण्ड्यास्म आत्मनेपदपक्षे लण्डयीशीष्ट लण्डयीशीयास्तां लण्डयीशीरन् लण्डयीशीष्ठाः लण्डयीशीयास्तां लण्डयीशीध्वं लण्डयीशीय लण्डयीशीवहि लण्डयीशीमहि लुङि परस्मैपदपक्षे अललण्डत् अललण्डताम् अललण्डन् अललण्डः अललण्डतम् अललण्डत अललण्डम् अललण्डाव अललण्डाम आत्मनेपदपक्षे अललण्डत अललण्डेताम् अललण्डन्त अललण्डथाः अललण्डेथाम् अललण्डध्वम् अललण्डे अललण्डावहि अललण्डामहि ततः लृङि परस्मैपदपक्षे अलण्डयिष्यत् अलण्डयिष्यताम् अलण्डयिष्यन् अलण्डयिष्यः अलण्डयिष्यतम् अलण्डयिष्यत अलण्डयिष्यम् अलण्डयिष्याव अलण्डयिष्याम आत्मनेपदपक्षे अलण्डयिष्यत अलण्डयिष्येताम् अलण्डयिष्यन्त अलण्डयिष्यथाः अलण्डयिष्येथाम् अलण्डयिष्यध्वम् अलण्डयिष्ये अलण्डयिष्यावहि अलण्डयिष्यामहि ततः निजभावपक्षे लटि लण्डति लण्डतः लण्डन्ति लण्डसि लण्डथः लण्डथ लण्डामि लण्डावः लण्डामः लिटि ललण्ड ललण्डतुः ललण्डुः ललण्डिथ ललण्डथुः ललण्ड ललण्ड ललण्डिव ललण्डिम लुटि लण्डिता लण्डितारौ लण्डितारः लण्डितासि लण्डितास्थः लण्डितास्थ लण्डितास्मि लण्डितास्वः लण्डितास्मः ततः लृटि लण्डिष्यति लण्डिष्यतः लण्डिष्यन्ति लण्डिष्यसि लण्डिष्यथः लण्डिष्यथः लण्डिष्यामि लण्डिष्यावः लण्डिष्यामः लोटि लण्डतु लण्डतात लण्डतां लण्डन्तु लण्ड लण्डतात लण्डतं लण्डत लण्डानि लण्डाव लण्डाम लङि अलण्डत् अलण्डताम् अलण्डन् अलण्डः अलण्डतम् अलण्डन् अलण्डाव अलण्डाम अलण्डाम् अलण्डम् अलण्डाव अलण्डाम विधिलिङ्गि लण्डेत् लण्डेतां लण्डेयुः लण्डेः लण्डेतं लण्डेत लण्डेयं लण्डेव लण्डेम आशीर्लिङ्गि लण्ड्यात् लण्ड्यास्तां लण्ड्यासुः लण्ड्याः लण्ड्यास्तं लण्ड्यास्त लण्ड्यासं लण्ड्यास्व लण्ड्यास्म लुङि अलण्डीत् अलण्डिष्टाम् अलण्डिषुः अलण्डीः अलण्डिष्टम् अलण्डिष्ट अलण्डिषम् अलण्डिष्व अलण्डिष्म लृङि अलण्डिष्यत् अलण्डिष्यताम् अलण्डिष्यन् अलण्डिष्यः अलण्डिष्यतम् अलण्डिष्यत अलण्डिष्यम् अलण्डिष्याव अलण्डिष्याम इति इमानि अत्र रूपाणि भवन्ति ततः अग्रे धातुः वर्तते तडभाषार्थः भाषार्थकः एषः धातुः भवति अत्र णिचि उपधावृद्धौ च लटि परस्मैपदपक्षे नाम णिचि उपधावृद्धौ ताडि इति धातुः भवति तत्र रूपाणि वदामः लटि परस्मैपदपक्षे ताडयति ताडयतः ताडयन्ति ताडयसि ताडयथः ताडयथ ताडयामि ताडयावः ताडयामः आत्मनेपदपक्षे
ताडयते ताडयेते ताडयन्ते ताडयसे ताडयेथे ताडयध्वे ताडये ताडयावहे ताडयामहे। लिटि परस्मैपदपक्षे ताडयाञ्चकार ताडयाञ्चक्रतुः ताडयाञ्चक्रुः ताडयाञ्चकर्थ ताडयाञ्चक्रतुः ताडयाञ्चक्र ताडयाञ्चकार ताडयाञ्चक्र ताडयाञ्चक्रुव ताडयाञ्चकृम। भुवि लिटि ताडयां बभूव ताडयां बभूवतुः ताडयां बभूवुः ताडयां बभूविथ ताडयां बभूवथुः ताडयां बभूव ताडयां बभूव ताडयां बभूविव ताडयां बभूविम। असि लिटि ताडयामास ताडयामासतुः ताडयामासुः ताडयामासिथ ताडयामासथुः ताडयामास ताडयामास ताडयामासिव ताडयामासिम। ततः लुटि परस्मैपदपक्षे ताडया नैव लिटि आत्मनेपदपक्षे ताडयाञ्चक्रे ताडयाञ्चक्राते ताडयाञ्चक्रिरे ताडयाञ्चकृषे ताडयाञ्चक्राते ताडयाञ्चक्रीड्वे ताडयाञ्चक्रे ताडयाञ्चकृवहे ताडयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे ताडयिता ताडयितारौ ताडयितारः ताडयितासि ताडयितास्थः ताडयितास्था ताडयितास्मि ताडयितास्वः ताडयितास्मः। आत्मनेपदपक्षे ताडयिता ताडयितारौ ताडयितारः ताडयितासे ताडयितासाथे ताडयिताध्वे ताडयिताहे ताडयितास्वहे ताडयितास्महे। लृटि परस्मैपदपक्षे ताडयिष्यति ताडयिष्यतः ताडयिष्यन्ति ताडयिष्यसि ताडयिष्यथः ताडयिष्यथ ताडयिष्यामि ताडयिष्यावः ताडयिष्यामः। आत्मनेपदपक्षे ताडयिष्यते ताडयिष्येते ताडयिष्यन्ते ताडयिष्यसे ताडयिष्येथे ताडयिष्यध्वे ताडयिष्ये ताडयिष्यावहे ताडयिष्यामहे। लोटि परस्मैपदपक्षे ताडयतु ताडयतात ताडयतां ताडयन्तु ताडय ताडयतात ताडयतां ताडयता ताडयानि ताडयाव ताडयाम। आत्मनेपदपक्षे ताडयतां ताडयेतां ताडयन्तां ताडयस्व ताडयेथां ताडयध्वं ताडयै ताडयावहै ताडयामहै। लङि परस्मैपदपक्षे अताडयत् अताडयताम् अताडयन् अताडयः अताडयतम् अताडयत अताडयम् अताडयाव अताडयाम। आत्मनेपदपक्षे अताडयत अताडयेताम् अताडयन्त अताडयथाः अताडयेथाम् अताडयध्वम् अताडये अताडयावहि अताडयामहि। विधिलिङि परस्मैपदपक्षे ताडयेत् ताडयेतां ताडयेयुः ताडयेः ताडयेतं ताडयेत ताडयेयं ताडयेव ताडयेम। आत्मनेपदपक्षे ताडयेत ताडयेयातां ताडयेरन् ताडयेथाः ताडयेयाथां ताडयेध्वं ताडयेय ताडयेवहि ताडयेमहि। आशीलिङि परस्मैपदपक्षे ताड्यात् ताड्यास्तां ताड्यासुः ताड्याः ताड्यास्तं ताड्यास्त ताड्यासं ताड्यास्व ताड्यास्म। आत्मनेपदपक्षे ताडयीशीष्ट ताडयीशीयास्तां ताडयीशीरन् ताडयीशीष्ठाः ताडयीशीयास्थां ताडयीशीध्वं ताडयीशीय ताडयीशीवहि ताडयीशीमहि। ततः लुङि परस्मैपदपक्षे अतीतडत् अतीतडयताम् अतीतडन् नैव अतीतडत् अतीतडताम् अतीतडन् अतीतडः अतीतडे अतीतडतम् अतीतडत अतीतडम् अतीतडाव अतीतडाम। आत्मनेपदपक्षे अतीतडत अतीतडेताम् अतीतडन्त अतीतडथाः अतीतडेथाम् अतीतडध्वम् अतीतडे अतीतडावहि अतीतडामहि। ततः लृङि परस्मैपदपक्षे अताडयिष्यत् अताडयिष्यताम् अताडयिष्यत् अताडयिष्यतम् नैव अताडयिष्यत् अताडयिष्यताम् अताडयिष्यन् अताडयिष्यः अताडयिष्यतम् अताडयिष्यत अताडयिष्यम् अताडयिष्याव अताडयिष्याम। आत्मनेपदपक्षे अताडयिष्यत अताडयिष्यताम् अताडयिष्येताम् अताडयिष्यन्त अताडयिष्यथाः अताडयिष्येथाम् अताडयिष्यध्वम् अताडयिष्ये अताडयिष्यावहि अताडयिष्यामहि। इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे धातुः अस्ति भाषार्थकेषु अन्तिमः अत्र पठ्यमानः अस्ति इति चिन्तयामि। नल इत्यपि नल इति भाषार्थकः भवति। भाषार्थकेषु अस्य परिगणनम् अस्ति। तर्हि नाम आहत्य प्रायः 50 धातवः अत्र भाषार्थकाः वर्तन्ते। नलधातोः रूपाणि वयम् अग्रिमे पाठे एव पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रारहन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं
तोषडूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः त्रयस्त्रिंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।